मयि मूर्तिं तत्र अधोमुखीं कृत्वा आकाशे लम्बाययेत्। पुनः अष्टमी रात्रौ पूर्वयामे गते सति रक्तमाल्याम्बरौ मन्त्री रक्तकृतानुलेपनः सम्यक् कृतलिपिन्यासः प्राणायामादिकर्षति। एवं त्रिविधां मूर्तिं निर्माय तत्तत् निर्दिष्टस्थानेषु स्थापयित्वा कृष्णाष्टम्यां रात्रौ पूर्वयामे रक्तमाल्या अम्बर मालाम् अम्बर इत्यादीन् धृत्वा कृतरक्तानुलेपन रक्तवर्णा भूत्वा सम्यक् कृतलिपिन्यासः अकारादिक्षकारान्त लिपिन्यासं विधाय प्राणायामादि कृत्वा और शुचिर्भूत्वा कुडवं पोतलवणं सुश्लक्ष्णं परिचूर्णितम्। एक कुडव परिमितम्। कुडव इत्यस्य चतुर्मुष्टिपर्यन्तं भवति कुडव। तो कुडवं पोतलवणम् अर्थात सामुद्रं क्षारलवणं सामुद्रलवणं सुश्लक्ष्णं परिचूर्णितं सूक्ष्म चूर्णं निर्माय दधि क्षौद्र घृतक्षीरे प्रोक्षयित्वा तत्र तस्योपरि दधि क्षौद्र भवति माध्वीक इत्यस्य क्षौद्रायिणी तस्य घृतेन दुग्धेन तस्य प्रोक्षणं कृत्वा संशोध्य आलोड्य गुडमध्वाज्यैर्विस्पष्टा अवयवामत तेन पुत्तलिकां मन्त्री चार्वङ्गीं कारयेत् बुधः। गुड मधु आज्य एतान् आलोड्य अर्थात सम्मिश्र्य तेन अतीव मनोहरां मूर्तिं कारयेत् चार्वङ्गीं मूर्तिं कारयेत् तस्यां च स्थापयेत् प्राणं। गुरोः आदेशविधानतः तस्यां पुत्तलिकायां प्राणप्रतिष्ठां कुर्यात्। अर्धो शतसंख्यं वा अष्टोर्ध्वसहस्रकं ऋक्पञ्चकं पञ्चविंशतिसंख्यं प्रतिकृतिं स्पृशन् पंचमंत्रेभ्यः अर्थात् ये लवणां भजे तीक्ष्णोऽसि द्वितीय लवणे हूयमाने तु अमुकस्य दहत्वग असृगमांसमेदो तन्तं दग्ध्वा नयमे शीघ्रमग्रे लवणस्य तेजसा मर्यात् ये रात्रिः शल्यवित्तस्य इति पंचमन्त्रान् जपित्वा कराङ्गन्यासादिकं कृत्वा स्वशरीरे क्रियते पंचवेः तस्य पुत्तलिकायामपि क्रियते सतारैः चिटिमन्त्राणि सतारे चिटिमण्ड ओम इति तारः चिटिः भवति। अत्र तारैः अस्य पूर्वम् आङ्घ्रीं क्रोम् इति पेक्ष्यत प्रयुज्यते। तो चिटिमन्त्रः भवति आङ्घ्रीं क्रोम् चिटि लवणचाण्डाली चिटि लवण चाण्डाली महाचाण्डाली चिटि चाण्डाली महाचाण्डाली अमुकं वैवशमान स्वा। अनेन मंत्रेण कंठ हृदय उरः नाभि कुक्षि एतेषु स्थानेषु मेढ्र पायु जानु जंगादिषु अस्य न्यासः क्रियते। ये चिटिमन्त्रः मया इदानीमेव उक्तम्। अधो गुह्यादभेदः स्यात् ऊर्ध्वं भेदो द्विगे सति आत्मन्येवं प्रविन्यस्य पुनः प्रतिकृतौन्यसे। स्वशरीरे पंचमंत्रेभ्यः और चाण्डाली मंत्रेभ्यः न्यासं विधाय प्रतिमायाम् अपि अनुरूपं न्यासं कुर्यात्। अर्थात् अंगुष्ठसन्धि प्रपद जंगा जानुरूपायुषु सलिंग नाभि जठर हृदयेषु स्तनद्वये कंधरा चिपुकास्येषु घ्राण त्रिकर्णयुग्मके ललाट शिरसोरण्यसेत् प्रतिमायाश्च संघर्षः। स्वशरीरे क्रियते उपरिष्टादधः शिरम् आरभ्य पादपर्यन्तम् और प्रतिमायां पादांगुष्ठम् आरभ्य और शिरः पर्यन्तम् ललाट शिरसोर्ण्यसे उपलपेतथ कुंडे अंतर्बहिर्गोमयवारिणः उपरि यत् कुंडं निर्मितम् आसीत् तस्य गोमयेन तस्य लेपनं विधाय साध्य सम्मुखमासीनम् आदत्यात् हव्यवाहनं
साध्यस्य अर्थात प्रतिमायाः पुरतः आसीनः हव्यवाहनम् आदद्यात् अर्थात अग्नेः आधानं कुर्यात्। पठ्यताम् अग्रे अग्रे सरलं। काव्य सम्मुखमासीना आदव्या भव्यवानं प्रज्वाल्य साध्यादुतरो काष्ठैरभ्यर्च्यते क्रमात् राजीकुशीत पुष्पादिभिस्तस्ते राजतादिके देवतां प्रतिपाद्यर्घं दत्त्वा कार्यार्थसिद्धे उपतिष्ठेत हुतस्यादावन्ते मन्त्रैरितीरितैः त्वमाननममित्तज्ञा निशाया हव्यवाना हविष्प्रदत्तेन तृप्तो भवतया का जप्तवेदो महादेव तप्तजाम्बो नदप्रभा स्वाहा पते विष्णुभक्ता लवनं दत्तवान् ईशे सर्वरि सर्वाणि ग्रस्तन्मुक्तं त्वया जगत् महादेवी नमस्तुभ्यं वरदे कामदाव तमो मयि महादेवी महादेवस्य सुब्रते त्रियामे पुरुषं उत्यावस्मानाय देव्युमे। त्वम् आननम् अमित्रघ्न निशाया हव्यवाहन। हे हव्यवाहन तत्र उपस्थापनं कथं कुर्यात्? हे हे हव्यवाहन, हे अग्निदेव, भवान् निशायाः मुखः। अत्र निशायाः हव्यत्वम् आननम् अमित्रघ्न, हे शत्रूणां नाशकः अग्निदेवता, त्वं निशायाः मुखं वर्तते। और मंत्रपूर्वम् अस्य निशायाः ग्रहणं कृत्वा हविषः ग्रहणं कृत्वा भवान् तृप्तः स्यात्। और हे जातवेद, हे स्वर्णकांति, हे महादेव, हे स्वाहापति, हे विश्वभक्षक, हे शत्रुविनाशक, मम तत्त्वं मम दत्तां लवणाहुतिं स्वीकुरु। एवं निशोपस्थानम निशाया उपस्थानम तस्य देवता कति सन्ति? अग्नि, दुर्गा और कालरात्रि। कालरात्रि अत्र निशा, निशायाः अत्र ध्यानं वर्तते। तस्य उपस्थापनं पठ्यताम्। ईशे शर्वरि शर्वाणि ग्रस्तं मुक्तं त्वया जगत् महादेवी न पश्यं वरदे का नमो मयि महादेवी महासूरदे त्रिग्रा महित्वा वशा आनय देव्यो में। हे उमा भगवती, भवती जगत्याम उपरि शासनम करो और विश्वे विश्वम स्वक्रोडे संस्थाप्य पश्चात मोचयति। यत्र रात्रि नाम कालरात्रि। रात्रि सूक्तादो या पठ्यते। रात्रि व्याख्याता इति पुरुत्रादि व्याक्षपि विश्वादिश्वयोदिता अस्यैव तांत्रिकपर्यायः अत्र प्रदत्तम्। त्रियामे पुरुषं हुत्वा वशमानय देवीमय। एव मा देवी त्रियामे त्रियामा भवति रात्रिः। तत्र मया यत्कृतं यस्य निमित्तं होमः क्रियते लवणचाण्डाली मन्त्रेण तं मम वशं मानय, मम वशीकुरु। कालरात्रि ज्ञानं तदनन्तरं दुर्गाध्यानं। दुर्गे सर्गाधिपते दुर्गसिंहोधनार्दले तत्र शंखधरे देवी दृष्टशत्रुः भयङ्करी। स्पष्टम्। तेद शत्रुन्मे वस्मानये चण्डिके शाकम्भरी महादेवी शरणं मे भवानगे भद्रकाली भवाविष्टे भद्रसिद्धिप्रदायिनी सपत्मान्मे अनदः शोषय तापय स्थूलतिसिक्त वज्रादेरुत्कृत्योत्कृत्य मारया महादेवी महाकाली रक्षास्मान् क्षतचितात्मिके पुनः प्रतिकृते रंगा सप्तकं निखिताय दक्षपादादिकं चित्वा पंचचरण प्रजपेन्मनु ताभ्यं संस्मृत्य शीतधीर्जुहुया सप्तसंख्या दक्षिणं चरणं पूर्वं ततो दक्षार्धकं पुनः दक्षहस्तं प्रति दलादूर्धं चोतकं पंचमं वामहस्तं च षष्ठं वामार्धमेव च सप्तमं वामपादं स्यात् अन्यापि स्यादुतक्रिया सप्त सप्त विभागो वा कर्माद् अंगेषु। ओम स्पष्टम्। सप्त सप्त विभागो वा क्रमादंगेषु सप्तकर्मसु सप्त सप्त विभागाः सन्ति। होमोऽन्यथा वा कुर्वन्तु वैकल्पिकेन
पूर्वं तु दक्षिणं चरणं भवेत् होमसमये दक्षिणं चरणम् आदितः कृत्वा होमः क्रियते साध्यस्य पुरा या पुत्तलिका निर्मिता तस्य दक्षचरणं हुनेत तदनन्तरं द्वितीयचरणं तदनन्तरं तृतीयं शिरः चतुर्थः वामबाहौ पञ्चमः ऊर्ध्वम् और षष्ठादो भागः सप्तमः वामपादः एवं सप्ताङ्गानाम् आहुतयः आहुतिः दद्यात् सस्वर्णाश्च समुक्ताङ्गाम् एवं होमं कृत्वा सुवर्ण अलङ्कृताः समुक्तां मुक्तादिभिः अलङ्कृता गौ शूणां रक्तवर्णां दद्यात् सत् सतर्णकां तर्णकं भवति वत्सादिविभूषितां गां गुरवे दद्यात् अंशुकं रुचकं धान्यं दत्वा सम्प्रीणयेत् गुरुं यत्र गुरोः प्रसादादेव लवणचाण्डाली इत्यादि सिद्धयः भवन्ति अतएव गोदानम् और सुवर्ण रुक्मादि दानं मत्सादि दानं गुरवे कुर्यात् एवं कृतेन मन्त्री इष्टं लभते ओम कर्म अदे पठ्यताम् कारणात् एतावता मन्त्रस्य आकर्षण और वशीकरण इति प्रयोगः आसीत् आं ह्रीं ह्रौं चिटी चिटी चाण्डाली महाचाण्डाली अमुकं मे वशमानय स्वाहा अनेन मन्त्रेण होमादिकं क्रियते किन्तु अत्र मारणं भवति यदि शत्रोः निग्रहः मारणम् अपि क्रियते चेत् तत्र किं कुर्यात् साध्यमावाङ्घ्रिपांशुभिः साध्यः साध्यस्य वामचरणेन चरणरजम् आदाय निम्बतिल सिद्धार्थ व्रणकृतैः सिद्धार्थ इत्यादि सिद्धतैलेन सम्यक् तिलसिद्धार्थ व्रणकृत तैलसंयुते ये व्रणकृत तैलः एकः तैलविशेषः भवति तस्य उपलेपेन शरीरे व्रणाः जायन्ते व्रणकृत तैलसंयुतैः हिङ्गु त्रिकटुकोपेतैः माहिषी मूत्रपेषिते महिषी मूत्रे हिंग त्रिकटु इत्यादि युक्तम ये निम्ब तिल सिद्धार्थ व्रणकृत तैल इत्यादि एतेषां पेषणं कृत्वा वराह पारावतयो पुरीषेण समन्तयो वराह ये सूकरस्य विष्टय और पारावत पक्षी विशेषस्य बीट इत्यनेन तस्मिन् सम्मृश्य एतैर्विमिश्रयित्वा तु लोणं पूर्वोक्तसंज्ञकं कुडव मात्रम् एक कुडव परिमितं लवणं तच्च लवणं सामुद्रलवणं स्यात् और श्लक्षणम् अतीव सुचिक्कणं स्यात् और सुष्ठुतया पिष्टं स्यात् तादृशम् एक कुडव परिमितं लवणं तस्मिन् सम्मिश्य तस्य पूर्ववत् पुत्तलिकां निर्मीयेत तस्मिन् प्राणप्रतिष्ठादिकं कृत्वा और तत्र क्वचित् मूत्र पेषितैः इत्यत्र मूत्रविषैरसि मूत्रविट् और विषैरपि तो विट् वाराः पारावतयोर्भवति मूत्र महिषी मूत्रं भवति एभ्यः पुत्तलिकां निर्माय कुण्डस्य दक्षिणभागे संस्थाप्य दुर्गां वा भद्रकालीं वा प्रणम्य यथोचितम् उपस्थिते अर्धरात्रौ सभ्यपाणी स्थशस्त्रकः सभ्यदक्षहस्तेन शस्त्रम् आदाय और वामपादं समारभ्य जुहुयात् पूर्वसंग वामहस्ते शस्त्रम् आदाय येन छित्त्वा पुत्तलिकायाः वामपादं छित्त्वा तं हुनेत दक्षिणपादं छित्त्वा तं तस्य होमं कुर्यात् और अयसो वशे सप्ताह प्रयोगेण मारयेत् ऋगुमात्मनः एवं रिपुणं वैरिणं मारयेत् मारणं भवति प्रायश्चित्तं भवति सर्वेषामपि अभिचाराणाम् आभिचार्यतो हि वारणं मोहनं वश्यं स्तम्भनम् उच्चाटनं विद्वेषणं सर्वेषाम् एव आभिचारिकानाम् आभिचारिकेभ्यः
प्रत्यवायः भवति। नारकिणः भवन्ति नारकिणाः भवन्ति शतजन्मनि चाण्डालः मृतश्वा चाभिजायते। एकशतवर्षपर्यन्तं स तु चाण्डालः जायते और तदनन्तरम् अन्तिमे जन्मनि स श्वानः भवति, आभिचारिक। अत एव यदि कदाचित् प्राणात्यये और आपदि अविचारादौ प्रवृत्तः स्यात् ब्राह्मणः यद्वा त्रैवर्णिकः, तो तदनन्तरं तस्य प्रायश्चित्तं कुर्यात्। प्रायश्चित्तं किम्? ताभ्यां रात्र्यां पोष्याथ परे हनीतु साधको प्राणायामाधिपैः गायत्री जपहोमकैः विमुक्तपातको भूत्वा स पुनर्विहरेद् वशी। तदनन्तरं रात्रौ स्नानादिकं विधाय प्राणायामं कृत्वा तदनन्तरं गायत्र्याः यथोक्तसंख्याजपं विधाय स प्रायश्चित्ती अर्थात शुद्धः भवति। अच्छा, और यदि मारणक्रिया यदि न संपद्यते, यथा सहस्रनाम पाठे लिखितं यो वाभिचारं कुरुते नाम साहस्रपाठकैः निवर्त्य तत्क्रिया तं वै हन्ति प्रत्यङ्गिराः स्वे। तो यदि कदाचित् स उपासकः स्यात् चेत् ब्राह्मणेषु विचारः न क्रियते, उपासकेषु कृष्णभक्तेषु विचारः न क्रियते, योषिदादिषु बालकेषु विचारः न क्रियते। एवं यदि कदाचित् एवं स्यात् चेत् तो तत् अभिचार सतो अभिचारः कर्तारं प्रति आगत्य तमेव मारयति। अतएव तस्य प्रतिकाराय कदाचित् कृतं अभिचारकर्म कर्तुरेव निष्ठं न कुर्यात् इति कृत्वा तत्र एका प्रत्यङ्गिरा भगवत्याः मन्त्रः वर्तते, अथर्वणप्रत्यङ्गिरा मन्त्रः वर्तते। तस्यापि मन्त्रः कीदृशः? यां कल्पयन्त्यपामार्गराजे घृतहवींषि च तदगष्टोत्तरशतावृत्त्या हुत्वा बलिं हरेत् दशसु वासासु दिवि च मन्त्रैरेतिर्यथा क्रमम्। मन्त्रः वर्तते अथर्ववेदे। यां कल्पयन्ति नूरयः कृत्यां क्रूरां वधूमिव तां ब्रह्मणा पनिर्णुमः प्रत्यक्कर्तारं यच्छतु। अत्र तां ब्रह्मणा पनिर्णुमः, अत्र नकारे णकारः वर्तते। नकारे मम पाठे णकारः वर्तते। अत्र नकारे तं ब्रह्मणा अपनिर्णुदुमः णकारः अथर्ववेदे। यां कल्पयन्ति नूरयः कृत्यां क्रूरां वधूमिव तां ब्रह्मणा अपनिर्णुमः प्रत्यक्कर्तारं यच्छतु। अस्य मन्त्रस्य एवं भावः वर्तते। ये अरयः अस्माकं प्रति कृत्यां कल्पयन्ति तां ब्रह्मणा ब्रह्ममन्त्रेभ्यः ब्रह्मवर्चस्वताम् आसाद्य वयम् अपनिर्णुमः प्रतिकुर्मः। सा क्रूरवधूवत् तमेव कर्तारं नाशयतु इति अत्र मन्त्रः वर्तते। इत्यादि मन्त्रेष्वाद्यन्तो मन्त्रौ पूर्णपुटितो इतरेपि तथैव उवा। तो केषाञ्चित् मते अत्र पद्मपादाचार्यमते अस्य यां कल्पयन्ति नूरयः मन्त्रस्य ब्रह्मा ऋषिः अनुष्टुपछन्दः प्रत्यङ्गिरा देवता ओम बीजं ह्रीं शक्ति। तो अस्य ऋषिछन्दादिविनियोगस्यात् अन्यथा मूलमन्त्रस्य अस्य कृत्या निवर्तनमन्त्रस्य अष्टाक्षरेभ्यः अर्थात् यां कल्पयन्ति हृदय नमः नूरय शिरसे स्वाहा त्रिगुणां कृत्यां कवचाय हुं वधियो नेत्रत्रयाय भूषण तां ब्रह्मणा निर्णुमः अस्त्राय फट् सम्पूर्णं मन्त्रं मनोदय अस्त्राय फट्। तो ललाट नेत्रद्वय गलबाहु हृदय नाभि पार्श्व कटिद्वय लिंगपादद्वयोः न्यासं कुर्यात्। ये भवति यां कल्पयन्ति नूरयः क्रूरां कृत्यां वधूमिव इत्यस्य विनियोग। अनेनैव तत्र प्रायश्चित्तं विधाय अस्य मन्त्रस्य जपः अपि कुर्यात्। प्रायश्चित्तं तु भवति गायत्र्या जपः, प्राणायामादिभिः गायत्री जपः, होमः इत्यादिभिः विमुक्तपातकः भवति। तत्र क्रूराभिचारादिजन्यपातकं नश्यति। तदनन्तरं बलिमन्त्रः। यो मयि पूर्वगतः पाप्मा पावके नेहकर्मणा इन्द्रस्त्वं देवो राजा जम्भयतु स्तम्भयतु मोहयतु वशयतु मारयतु नाशयतु बलिं तस्मै प्रयच्छतु कृतं मम शुभं मम शिवं मम शान्ति स्वस्तयनं मम। बलिमन्त्र अस्य अर्थः भवति
यः मे अग्निगतः यमगतः निरतिगतः वरुणगतः यत् पापं पाप्मा तत्सर्वं नश्यतु। आगे पठ्यताम्। जी मंत्र बलिमन्त्राः। जी। यो मे अग्निगता यो मे यमगता गता वरुणगता यो मे वायुगतः यो मे पौमगतः यो मे ईशानगतः यो मे अधोगतः यो मे ऊर्ध्वगतः यो मे पातालगतः यो मे दिवीगतः पाप्मा पावकेनेः कर्मणा पूर्यत्वं देवो राजा जम्पयतु कम्पयतु मोहयतु वक्ष्यतु मारतु नाशयतु बलिं यां कल्पे यां कल्पयन्तीत्यक्त्या ब्रह्मानस्तु पुत्यङ्गिरकर इत्याद्या ओम बीजम ह्रीं शक्ति अष्टचतुश्चतुश्चतुः तद्भिः अक्षर अंगानि भ्रू मध्य नयन भ्रू मध्य नयन गल बाहुद हन्ना विपार्श्वद्वये कटिद्वयान् अंधु पादद्वयेषु न्यासा खड्ग चर्मधरा कृष्णा मुक्तकेशी दिगंबरा संदृष्टा सुदर्पा पकर्पा वर्णा भक्षिता ध्येय ज्ञाम कल्पयन्ति नोरयः क्रूरां कृत्यां वधूनिवातां ब्रह्मणा अपनिर्नुद्मा प्रत्यक् प्रत्यारमृत्सदु इति मन्त्रः। यत्र विपरीतं पठ्यते भवतः अस्मिन् व्यत्यासः वर्तते। जी। अस्मिन् ये यां कल्पयन्ति नोरयः इति गायत्री जप इति पुरश्चरणानन्तरं मन्त्रः दीयते। अत्र कश्चित् पौर्वापर्ये व्युत्क्रमः जातः। एवं दिशासु देवताभ्यो बलिं हरेत बलावेव कृते शत्रोराशु कृत्या प्रणश्यति। बलौ बलिदाने नैव शत्रूणां कृतां कृत्या प्रणश्यति। तत् प्रणवयुगलं भ्रूयुगमान्तस्थितम् ओम ओम भ्रूयुगमान्तस्थितं भूयुगम प्रणवः ओंकारः तत्र ओम ओम भूयुगलं ठः और भूग्रीयवे पुनः तत्र औं तदनन्तरं आं ह्रीं क्रों पुनः ह्रीं पुनः ग्लौं एवं यंत्रं निर्माय जम्भादि अष्टकं लिख्यत। जम्भादिकं लिखित्वा और साध्य नाम अंकितं कृत्वा और मंत्रस्य जब लवणमन्त्रस्य आं ह्रीं क्रों चिटि चिटि चाण्डाली महाचाण्डाली अमुकं विवशमाने स्वाहा अनेन मन्त्रेण जडः भवति, स्तम्भनं भवति। जम्भाष्टकं जम्भय तम्भय पठ्यताम्। जम्बो तम्बो लीप्य तथा बन्धमोयो इत्यनन्ता तथा कृते जम्भाध्यक्षो वितान् द्विखान्तिकाः अत्वा लवणे आदय इति लिखितं बलयितमथो वलयितमथो जम्भाद्यष्टौ लिखेत कुरुते जडम्। तो जम्भाद्यष्टम किम जम्भय स्तंभय बंधय मोहय और जम्भय जम द्विप्रकारम जम्भय जम्भय स्तंभय स्तंभय बंधय बंधय मोहय मोहय एवं बंधाष्टक मंत्र। अच्छा वशीकरणम अपरम सर्वान्ते अथवा लवणे परागभूतै ये वैकल्पिक मधुराते पुनरष्टमी निषाब्दं जुहियात् चतुर्दशे निशान्तं कुड्वोन्मितमेव बिरेव मन्त्रैः नारीं नरं वा नगरं नृपान् वा ग्रामान् जनान् वा मनको अनुरूपं वशीकरोत्येव हुतक्रियेयं चिराय नैवात्र विचारणीयम् इति लवणं एक पुरव चतो मुष्टि पर्यंतम लवणम त्रिमधुरेण सम्यक सम्मिश्र्य अष्टमीमारभ्य चतुर्दशी पर्यंतम मध्यरात्रौ यदि अनेन लवणचाण्डाली मंत्रेण हुनेत होमं कुर्यात् तो सर्वेपि तस्य वशकाः भवन्ति इति लवणमनोर्विधानमेवम् इति इति लवणम् इति लवणमनोर्विधानमेवं प्रणयगदितं द्विविधप्रभेदनिन्दं विधिवदमुन्नदारेण स्थितं प्रयुज्यं प्रयतिफलं निलिवाञ्चितं चिराग। अस्य अग्रे भवति त्र्यम्बकम् इति मन्त्रस्य जपः अनुष्टुप् मन्त्रस्य एक त्रयस्त्रिंशत्तमे पटले
अनुष्टुभः संग्रहतो विधानं संग्रहतः श्लेषः तत्र त्र्यम्बकम् इत्यास्य बहुप्रकाराः सन्ति बहुविधः जपः क्रियते अस्य ऋषिछन्दादिप्रयोगाः अपि विद्यन्ते तत्र अविवक्ष्ये सहितस्य महितस्य मन्त्रस्य अनुष्टुभस्य संग्रहतो विधानम् एतावता आग्नेयसम्बन्धात् त्रिष्टुप् इत्यस्यैव अवान्तरभेदाः आसन् लवणचण्डादिपर्यन्तानां त्रिष्टुप् मन्त्रस्य त्रिष्टुप् इत्यस्य अपि अधिष्ठात्री दुर्गा एव भवति दुर्गा भद्रकाली तो तस्याः एव मन्त्राणां पर्यायाः 32तमे पटले मीमांसिताः इदानीम् अनुष्टुप् इत्यस्य संग्रहतो संक्षेपेण विधानं वक्ष्यति ऋषिः छन्द इत्यादिन्यासः जप अर्चा हवन अस्य कथं करणीयम् इत्यस्य विस्तारः भविष्यति त्रिष्टुप् अपि अत्र अनुष्टुप् नाम अत्रापि छन्दो विधानान्नेति चेत् न चेतोवर्पणनिगदात् तथा हि दर्शनम् अनुष्टुप् इत्युक्ते सति त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात् मृत्योर्मुक्षेमामृतात् इत्यस्यैव ग्रहणं भवति यथा त्रिष्टुप् इत्यनेन तस्य भवति जातवेदसे सुनुवाम इत्यस्य ग्रहणं भवति एवं गायत्री इत्यनेन अपि तत्सवितुर्वरेण्यम् इत्यादि चतुर्विंशत्यक्षरायाः गायत्र्याः ग्रहणं भवति अच्छा जी कति समयः कति अवशिष्टः 10 फलानि नामत् चण्डीपाठे अपि भवति अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भोजरा खेचराश्चैव जलजा शोभतीशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अंतरिक्षचरा घोरा डाकिन्यश्च महाबला ग्रहभूतपिशाचा च यक्ष किं वर्तते राक्षसान् नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते एनं वा कुर्यात् रक्षोघ्नमन्त्रान् वा जपेत् अथवा ये क्रियां क्षुद्रक्रियाभिचारादि क्रियां प्रतिकर्तुम् अस्य मन्त्रस्य विनियोगं वा कुर्यात् यस्य यां कल्पयन्ति नो रयः कृत्यां क्रूरां कृत्यां वधूमिव तां ब्रह्मणापनिर्णुदमः प्रत्यक्कर्तारं रक्षत् अस्य वा विनियोगं कुर्यात् चण्ड्यामपि वर्तते ततो निशुम्भः सम्प्राप्य चेतनां मात्तकार्मुकः आजगान शरीरदिव्यै अग्रे किमस्ति आजघान शरीरदेवीं किं कालीं केसरिणं तथा अस्य मंत्रस्य संपुटितेन पाठेन अविचारजन्यबाधा नश्यति और अविचार कर्तुरेव प्रत्युत अनिष्टं भवति त्रिकोणाकृति ही भगवती ज्ञानेच्छा क्रिया और चित्त शक्ति ही यदि वामा ज्येष्ठा रौद्री अंबिकादिक्रमेण श्रृंगाटकारतां प्राप्ताः स च श्रृंगाटकः पंचकोणात्मक आकारस्य पंच अवयवेषु अवयवान् व्याप्नोति पंच अवयव आकारः पुनः एतेषां पंचबिन्दवः उपसंहृत्य कामकलायाम् अंतर्भाव्यन्ते कामकलायाः सर्वात्मकत्वं जगज्जन्मादिहेतुत्वं तत्र मीमांसिकम् आसीत् कामकलाया अत्र निरूपणं भवति सा एव कामकला कामकलारूपिणी कुण्डलिनी शक्तिः शृङ्गाटकपीठात् मूलाधारगतचतुर्दल मध्यपदमत्रिकोणकुलस्थानात् यदोल्लसितशृङ्गाटपीठात् कुटिलरूपिणी शिवारकमण्डलं भित्त्वा द्रावयन्तीन्दुमण्डलम् शृङ्गाटकपीठं मूलस्थाने उच्छूनतां प्राप्ता सा भगवती ततः उल्लसति उपरि गच्छति और शृङ्गाटक वन्यमण्डलं भित्त्वा शिवार्कमण्डलं भित्त्वा शिवार्कमण्डलं भवति नाभिम् आरभ्य अनाहतपर्यन्तं मतान्तरे ललाटपर्यन्तं ततः उपरि भवति इन्दुमण्डलं शिवार्कमण्डलं भित्त्वा तदनन्तरम् इन्दुमण्डलं द्रावयति
इंदुमंडलम दशति कुंडलिनी शक्ति दष्ट्वा सूर्य चंद्रमंडलात् स्रावः अमृतस्य स्रावः भवति तेन अमृतस्रावेन तदुद्भवामृतस्यन्द परान परमानन्दनन्दिता तेन अमृतस्य यत् चन्दनं भवति इन्दुमण्डलस्य ते तां पीत्वा भगवती कुण्डलिनी अतीव अतीव आनन्दनन्दिता अर्थात् परमानन्दे निमग्ना जायते निमग्ना भवति चन्द्रमण्डलं द्रावयन्ति तत् अयमर्थः महासामरस्य आनन्दानुभवरूप अमृतस्य आनन्दपरमानन्देन नन्दिता पारिपूर्ण्यम् आकाङ्क्षणीय राहित्यम् पारिपूर्ण्यम् आकाङ्क्षणीय राहित्यम् अतः यतः स्वतः पूर्णं अन्यत् किमपि पूर्णत्वं तत्र नावशिष्यते सावशेषत्वे सति सावशेषत्वे पूर्णत्वानन्तरं किमपि प्रापणीयं यद्वा आकाङ्क्षणीयम् अवशिष्यते तो परिपूर्णता पारिपूर्ण्यम् आकाङ्क्षणीयराहित्यम् अन्यत् किमपि नाकाङ्क्षते स्वस्मिन् सुसंविदाकारतया आत्मरति आत्मक्रीडा आत्ममिथुनः यदा यथा उपनिषत्सु प्रोक्तं तादृशीम् अवस्थां प्राप्नोति भगवती कुण्डलिनी तदुक्तं रहस्य गुरुभिः आकाङ्क्षणीयमपरं येन नाथ न विद्यते तव तेनाद्वितीयस्य युक्तं यत् परिपूर्णतां संभाषयन् उत्पलदेवाचार्यः लिखति आकाङ्क्षणीयमपरं येन नाथ न विद्यते आकाङ्क्षा भवति अन्योन्यमुखापेक्षा अन्यमुखालोकापेक्षा अर्थात् पारतन्त्र्यम् यः स्वतः पूर्ण न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः परिपूर्णता ही नाम यत्र किमपि आकाङ्क्षणीयं न विद्यते यं लब्ध्वा न परं लाभं मन्यते नाधिकं ततः तं विद्या दुःख संयोग वियोगं वियोगः वियोगं योगसंयुतम् अत्र शुद्धः पाठः किं वर्तते वियोगम योग संगीत वियोगं योग दुःख संयोग वियोगम दुःखेन दुःखसंयोगस्य वियोग नामरूपः तद्भवति तदा तत्रापि पूर्णावस्थाया एव अत्र उल्लेखः वर्तते यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः योगस्य अद्वितीयस्य युक्तं यत् परिपूर्णता अद्वितीयस्य परिपूर्णता शिवात्मैक्य परशिवात्मैक्य भावः यद् वर्तते तदनन्तरं किमपि आकाङ्क्षणीयं न विद्यते व्याख्यात सामरस्य विषये अभियुक्तोक्तेः तो सामरस्यं कीदृशं चंद्रमंडलम दष्ट्वा और तदनन्तरं सूर्यकुंडलिनी चंद्रमंडलम सूर्यमंडलम चंद्रमंडलम अग्निमंडलम भित्वा भगवती तत्र सहस्रारे यद्वा द्वादशान्ते यद्वा भैरवबिले पर्यन्तं तटिल्लेखा तन्वीं तवन शशि वैश्वानरमयीं षण्णामप्युपरि कमलानां तव कला महापदमाटव्यां मृदुमलमायेन मनसा महान्तः पश्यन्तो ददति परमाहलादलहरि द्वादशान्ते अतीव सूक्ष्म तडिल्लेखा तन्वी इति भवति विज्ञानभैरवे प्रोक्तं मूलाधारे अतीव पीवरा सुपुष्टा भगवती कुण्डली उपरि गच्छन् तनुतां भजते तनुकथं यतो आश्यानता भवति पंचमहाभूतसंयोगेन पार्थिवं कलेवरं मूलाधारे अम मंडलम मणिपूरके अर्थात स्वादिष्ठाने और आग्नेयं भवति मणिपूरके वायव्यतनुर्भवति अनाहते शुद्धचिदाकाशमयी विशुद्धिचक्रे आज्ञाचक्रे केवलं तडिल्लेखा तन्वी आज्ञा नाम किंचित स्थायित्वं यत्र भवति तस्य नाम भवति आज्ञा तत्र केवलं तडिल्लेखा तन्वीं और ततः सहस्रारं प्रति गच्छति तत्र भवति अतीव सूक्ष्मरूप मूलाधारा स्फुरिततडिदाभा प्रभा सूक्ष्मरूपो दृगच्छान्त्या मस्तकं मणुतरा तेजसा मूलभूता मूलाधारा तो स्फुरत्तडिदाभा तडिदाभाः यद्यपि कोटि सूर्य तत्र सहस्रभानुमण्डल वती आभा भवति यद्वा अनेक कोटि चंद्रमंडल सदृशं
द्युतिर्भवति तो तथापि उपरि उपरि गच्छन्ति भगवती सूक्ष्मरूपा सूक्ष्मतां व्रजति और द्वादशान्ते अतीव कृशकाया जाए दृगच्छन्त्या सूक्ष्म रूप उद्गच्छन्त्या मस्तकमनुतरा मस्तके मस्तकात् आज्ञाचक्रात् उपरि सहस्रार पर्यन्तम् अनुतरा अतीव सूक्ष्मा भवति तेजसां मूलभूता सौषुम्नाध्वच्चरण निपुणा सा सवित्रानुबद्धा सौषुम्नाय वर्तमनि चरणे या अतीव निपुणा अर्थात यथा कुंडलिनी तर्हि अत्र कुंडलिनी जागरणे हठयोगोपायानां साधकैः आचार्यैः निषेधः क्रियते भगवती कुंडलिनी भक्तिपूर्वकम् उत्थाप्यते अतीव भक्त्यतिशया यद्वा ये सप्तशती पाठेन बाह्ययन्त्रविग्रहादौ अर्चनेन देव्याः शक्तिपीठेषु यात्रादिकं विधाय या भगवती अस्मदादिभिः प्रसाद्यते सा एव योगिनां मूलाधारे कुण्डलीरूपेण निवसति देवी भागवते वर्तते शालग्रामे भगवती किं वर्तते तुलसी रूपेण तिष्ठति तदेव योगीनां हृदये हृल्लेखा रूपेण भगवती तिष्ठति तो सा भगवती किं भवति स्वतः तस्मिन् तु सर्वज्ञत्वबीजं ज्ञानेच्छा क्रिया इत्यादीनां शक्तीनाम् एव ततः एव प्रादुर्भावः भवति अतएव स्वतः सौषुम्णात्थच्चरणनिपुरा स्वयं भगवती सौरं चान्द्रं धाम विहाय ज्वलिताङ्गीं स्वतः हि सौरचान्द्रं भवति शुक्लकृष्ण गति हेदे जगतः शाश्वती मते एकया यात्यनावृत्तिः अनावृत्तिम् अन्यया आवर्तते पुनः तो सुषुम्ना मार्गेण गच्छति तया सुषुम्ना मार्गेण देवलोक प्रतिपत्तिकरी भवति कुंडली शक्ति सुषुम्ना मार्गम् अवलम्ब्य उद्गच्छति भगवती किं करोति ब्रह्मलोक पर्यन्तं गच्छति तत्र ततः अपि भवति ततः अपि ब्रह्ममण्डलं भित्त्वा तदनन्तरं स्वस्वरूपे अवस्थितिर्भवति अन्यथा ततोपि आवर्तनं भवति किन्तु यथा धूम्रमार्गेण गच्छतां तत्र अन्यया आवर्तते पुनः अन्येन तत्र पितृतर्पणादिभिः श्राद्धादिकं विधाय धूम्रयानेन गच्छन् ततः पुनरा आवर्तनं भवति तो सुषुम्ना भगवती यदि सम्यक् आराधिता भगवती कुण्डली मार्गद्वयं विहाय सुषुम्ना वर्तमना सुषुम्ना अध्वना चरणे अतीव निपुणा सा स्वयं एव सुषुम्ना वर्तमानम् अवलम्ब्य उपरि सहस्रार द्वादशान्त यदवा सप्तदशान्त पर्यन्तम् उद्गच्छति सा सवित्रानुबद्धा ध्याता सावित्र अर्थात गायत्री इत्यादि अनुबद्धा यद्वा सवित्रानुबद्धा सा सवित्रा अर्थात जगज्जन्मादि हेतुत्वं सदादि विशिष्टत्वं भगवत्यापि वर्तते गायत्र्यादिवत् ध्यात्वा सद्यो अमृतमथरवेः श्रावयेत् सार्धसोमा तदनन्तरं सहस्रारे तत्र चन्द्रमण्डलं दृष्ट्वा पूर्णचन्द्रमण्डलम् आज्ञाचक्रम् आरभ्य द्वादशार्पर्यन्तं केवलं चन्द्रमण्डलम् एव भवति ततः परं भवति सादाख्या कला सादाख्या सप्तदशी कला उपरि भवति तत्र गत्वा ततः तत्र यं सादाख्यां कलां पूर्णचन्द्रमण्डलं योषित अर्थात कुण्डलिनी शक्तिः दशति ततः सद्यो अमृतमथरवेः श्रावयेत् सार्धसोमम् सौर्यामृतम् और सोमामृतम् इति प्रपञ्चसारे एव लिखितं किन्तु अत्र सार्ध सोम इति युक्ते तत्र सद्यो अमृतमथ रवेः अमृतं न भवति रविमण्डलात् विषस्य स्रावः भवति अतएव योगिभिः दिवाकाले कुण्डलिनी उत्थापनं योगिनः न कुर्वन्ति रात्रौ कुर्वन्ति कृष्णपक्षे न कुर्वन्ति शुक्लपक्षे कुर्वन्ति यतो हि तत्र भित्त्वा सूर्यमण्डलं भित्त्वा ततः विषस्य स्रावः भवति अमृतस्य न किन्तु अत्र प्रस्थानभेदाः सन्ति तत्र मार्गम् अवलम्ब्य सर्वोऽपि जनाः अत्र केवलं गुरुनिष्ठा गुरुपरम्परातः यत् प्राप्यते यादृशं प्राप्यते तम् अनुसर्
सरदाम् एव भवति सिद्धिः अतिप्रेहणीयत्वात् सर्वजनागोचरत्वात् च कुलयोषित् अत्र कुलयोषित् नाम कुण्डलिनी शक्तिः कुलयोषित् कुलं त्यक्त्वा गच्छेत परपुरुषं प्रति ये अत्र कूटाक्षरैः हठयोगप्रदीपिकायाम् अन्यत्रापि आगम तंत्रशास्त्रे लिखितं कुलयोषित कुलं त्यक्त्वा अर्थात कुलयोषित कुलं शरीरम् इत्याहुः कुलं त्यक्त्वा अशरीरिणं परपुरुषं परमपुरुषं प्रति गच्छति तत् अर्थान्तरोः अत्र केवलं अस्य गोपनीयत्वात् एव आगमेषु एवं निरूपितम् तस्मात् त्रिकोणपीठादूर्ध्वं गच्छति अकुलबिन्दुरूप परपुरुष समागमेच्छया यदा काचित् स्वैरिणी अभिसारिका नायिका स्वभर्तारं विहाय कुटुंबं विहाय और गहने निबिडे गहने स्व प्रियतमं प्रति गच्छति तथैव कुंडलिनी शक्ति कुलयोषित कुलं त्यक्त्वा तत्र कुलं नाम शरीरं कुलयोषित नाम कुंडलिनी त्यक्त्वा नाम तस्य अग्नि सूर्य चंद्र मंडलं भित्त्वा यान्ति परपुरुषं प्रति तदा तामेव शक्तित्रय बीजत्वात् त्रिवृत्तकृत सर्वार्थ प्रविलापनेन विकास भूमिम् उपगूहत इति यावत् अस्य अर्थः कुलयोषित कुलं त्यक्त्वा 14वाः श्लोकः कुलयोषित कुलं त्यक्त्वा परम पुरुषमेति सा निर्लक्षणं निर्गुणं च कुलरूप विवर्जितम् तत्र साधारणतया या आविसारिका नायिका वर्तते सा आविसारिका नायिका कुलं स्वश्वशुरमन्दिरं विहाय और प्रियतमं प्रति गच्छति कुलं त्यक्त्वा तत्र लोकभीतिं लोकलज्जां विहाय यथा अत्र यथा इति स्वयं मोहनी महासाः सामरस्य महानन्दानुभव अमृतस्यन्दनात्मक परमानन्देन नन्दिता परिपूर्ण तादृशी रहस्य गुरुः उत्पलदेवाचार्य निरलक्षणं निरदुन्दं निर्गुणं च कुलरूप विवर्जितम् निर्लक्षणं कीदृशं परं पुरुषं निर्लक्षणं लक्षणादिभिः अलक्ष्यम् अचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतं यच्चतुर्थं मन्यन्ते स आत्मा स विज्ञेयः तादृशं तुरीयम् आत्मानं भगवती तं प्रति गच्छति निर्गुणं तत्र गुणादिवर्जितं यद्वा नीलपीत इत्यादि गुणवर्जितं यद्वा त्रिगुणातीतं कुलरूप विवर्जितं कुलरूपाणां कुलानां रूप यदि कुलव्यूह इत्यादि नव कुलादि व्यूहाः सन्ति तानि अपि तत्र न भवन्ति व्यूहाः अपि तत्र न सन्ति तादृशं परमपुरुषम् उपैति ऐति मूलाधारात् स्फुरतडिदेवाधार सूक्ष्मरूपो इति अत्र ऋजुवर्ष्णिकारेण अस्य पत्नी आगमभाषया कुलेश्वरी देहाभिमानिनी संविद् इत्यर्थः कुलं त्यक्त्वा शरीरं तत्र प्रोक्तं दृश्यं शरीरं यस्य सम्पूर्णं प्रमेयजातं षट्तत्त्वात्मकं प्रमेयजातं तस्य शरीरं भवति यथा देवदत्त चैत्र मैत्र इत्यादीनां गौरः कृष्णः प्रांशुः खरवः इत्यादि तादात्म्येन शरीरम् एव तेषां गृहं भवति तद्वत् न षट्त्रिंशत् तत्त्वात्मकं प्रपञ्चं षडध्वनां तत्त्वशोधने कृते सति तत्त्वानां तत्त्वमयं शरीरम् एव तस्याः वा शरीरं भवति तो यावत् तस्याः वित्थानं न भवति कुलेश्वर्याः कुलकुण्डलिन्याः तावत् शरीरम् एव गृहं भवति अत्र उक्तं शरीरा हम तत्र रह तव समयबाह्यः गिरिषुते शरीराहङ्कारं रहयितुं तव समयबाह्यः शरीराहङ्कारं रहयितुं न शक्नोति दुर्लभः देहाभिमानं ये तत्र पुस्तके वर्तते या देहे अहमिति स्थितिः सा महा
वीचि वल्लरी सा महापातकं देहे देहोम इति अभिमानं तत्र किं प्रोक्तं देहाभिमानपाशेन चिरं बद्धोऽसि पुत्रक बोधोऽहं ज्ञानखड्गेन तन्यकृत्य सुखी भव तत्सर्वं केवलं वाचां विलासमात्रं भवति यावत् कुण्डलिन्याः संवितः उल्लासः न भवति तावत् देहाभिमानं न व्येति ग्रहयितुं शरीराहंकारं तव समयबाह्यः गिरिसुते हे गिरिसुते तव समयबाह्यः अर्थात ये कुंडलिनी योगम यह न जानाति तस्य देहाभिमानं कदानीम अपि न व्येति तो कुंडलिन्याः व्यत्यतायां कुंडलिन्यां शरीरं तत्र चैत्रमैत्रादीनां शरीरं न भवति किन्तु त्रिंशत् तत्त्वात्मकं शरीरं योगिनः जायते अर्थात दृश्यं शरीरम् आगमभाषया कुलेश्वरी देहाभिमानिनी संवित् कुलेश्वरी यावत् कुले प्रसक्ता तावत् देहाभिमानिनी अत्र देहं किं शरीरं न स्थूलं भौतिकं शरीरं नहि किन्तु षट्त्रिंशत् तत्त्वात्मकं शरीरम् षट्त्रिंशत् तत्त्वसमुदाय रूपं शरीरं कुलं तदभिमानं विसृज्य स्वयमेव यदानीं चैतन्ये इति यावत् भवति आरोहदशायां इदानीं कुण्डलिनी प्रमाणप्रमेयभेदं विसृज्य स्वसंविदाकारतया स्वप्रकाशात्मना परमेश्वरेण ऐक्यं सामरस्यापन्ना भवति तावत् तदानीं भवति देहाभिमानं स्वयमेव प्रविगलति देह प्रमात्रता स्वयमेव नश्यति तो परम अन्यत कृष्टम अर्थात शरीरं कुलं षट्त्रिंशत् समुदाये यत् अहंता अभिमानं भवति तद्भवति कुलम् उत्तम तं कुलाभिमानं षट्त्रिंशत् तत्त्वसमुदायेन तादात्म्यं विसृज्य देहप्रमात्रतां त्यक्त्वा परम अग्न्यं परम अन्यम् उत्कृष्टं च अकुलस्थानवर्तिनम् अकुलस्थानं देहोत्तीर्णं षट्त्रिंशत् तत्त्वातीतं स्वप्रकाशात्मनः परमशिवः शिवं प्राप्नोति तेन च ऐक्यं भजति अखंड सामरस्याकार जायते पुरुषं पूर्णं पुंस्तयुक्तं च अकृत्रिमम् अकृत्रिम प्रमातारम् पुरुषः नाम पूर्णं पुंस्तयुक्तं च अकृत्रिम प्रमातारं तत्र कृत्रिम प्रमातारः शून्य प्रमातारः भवन्ति मायाधस्तनीयाः माया अधस्तनीयाः माया राग कला काल विद्या नियति इत्यादि और प्रकृति पुरुष पर्यन्ताः भवन्ति एतं मायाम् आरभ्य और पृथ्वी पर्यन्तानां भवति शून्य प्रमाता यद्वा कृत्रिम प्रमाता इति नाम तो यदानीम् उपरि गच्छति कुण्डलिनी तदानीम् अकृत्रिमं प्रमातारम् अकृत्रिम प्रमाता भवति पूर्णाहंतायाः स्फारः इदन्ता अथवा यद्वा चैत्यस्पर्शवर्ज्याः स्वप्रकाशात्मना परमेश्वरेण अविनाभावः भवति अकृत्रिम प्रमातृत्वं पूर्णप्रमातृत्वं वा यद्वा पूर्णाहंतायाः स्फारः भवति तं प्रति गच्छति गच्छनं नाम गमनं नाम काचित् कुलांगना चिरकालं कस्यचित् गृहिणी भूत्वा अत्र कुलांगनायाः अत्र दृष्टान्तं दीयते काचित् कुलांगना चिरकालं कस्यचित् गृहिणी भूत्वा गुप्त्वा वर्धमाना सती कटकावलम्बनेन दैशिकसंकेतं ज्ञात्वा तो कस्यचित् गृहिणी भूत्वा नाम मूलाधारे सदा कुण्डलिनी देह और देहादिभिः कर्णेन्द्रियैः यत् प्रमीयते तस्मिन् सत्तत्व बुद्धिं निदधानाः कुले प्रसक्ता भवति ते भवन्ति अकृत्रिम प्रमातरी प्रसक्तिः तो सा देशिकाख्य कटकावलंबनेन कटाक्षावलंबनेन तत्प्रदर्शित मार्गानुसारेण तत्र लिखितं योगशास्त्रे कुंडलिनी शास्त्रे एवं षट्त्रिंशत् तत्व निग्रवीता कुंडलिनी शक्तिः देशिकोपदिष्ट नादानुसंधानादि केन तमेन अन्यतमेन उपायेन प्रबोध्य और उपरि वंशं संसम इत्यादि पत्रात् दलात् दलं नीत्वा उपरि सहस्रार पर्यन्तं प्रापयेत्
तो देशिककटाक्षावलम्बनेन तत्प्रदर्शितमार्गानुसारेण देशिकेन यः मार्गः प्रदर्शितः कुण्डलिन्या जागरणं यथा तत्र शक्तिपातेन शक्तिसञ्चारिणी मुद्रया दण्डाहत इवोरगी यथा दण्डेन आहता उरगी सर्पिणी स्वयम् एकस्मिन्नेव क्षणे व्युत्थिता भवति तद्वदेपि हठयोगेन कुण्डलिनी उपरि नीयते इडा पिङ्गलयोर्मध्ये बालरण्डा तपस्विनी हठात्कारेण गृह्णीया तद्विष्णोः परमं पदं विकूटाक्षयता अत्र प्रोक्तं कुलकुण्डलिनी कुलं त्यक्त्वा कुलयोषितकुलं त्यक्त्वा किं वर्तते कुलयोषितकुलं त्यक्त्वा परं पुरुषमुपैदिशा तद्वत् तत्रापि प्रोक्तम् इडा गंगा यमुनयोर्मध्ये बालरण्डा तपस्विनी हठात्कारेण गृह्णीया तद्विष्णोः परमं पदं सा बालरण्डा तपस्विनी कुण्डलिनी शक्ति एव और इडा पिंगला इत्यनयोः एव अत्र तान्त्रिके प्रसंगे इडा पिंगला इति नाडी यमुना गंगा यमुनयोर्मध्ये इत्यनेन उपलक्ष्यते मूलाधारे तत्र हठात्कारेण हठयोगिनः यद्यपि हठात्कारेण शक्तिसञ्चालिनी मुद्रया यद्वा कुम्भकेन प्रच्छदनादिभिः सा दण्डाहत इवोरगी कुण्डलिन्याः वित्थानं भवति तत् अत्र आगमिकाः न प्रशस्यन्ते न आगमिकैः न प्रशस्यते गुरूपदिष्टरीत्या गुरुणा यथा कुण्डलिनी गुरोः सूक्ष्मशरीरेण शिष्यशरीरं प्रविश्य स्वयं यथा प्रातः कृत्य समये कुण्डलिनीमुत्थाप्य चक्रान्तरं नीत्वा सहस्रारे शिवेन ऐक्यं प्रापयति तथैव शिष्यशरीरं प्रविश्य शिष्यकुण्डलिन्या ऐक्यं प्राप्य तद्वद् शिष्यशरीरेऽपि कुण्डलिनीम् उपरि उपरि नयति और शिवेन एकतां प्राप्नोति इत्येव अत्र दैशिककटाक्ष अवलम्बनेन तत्प्रदर्शितमार्गस्य अनुसरणं महाभोगप्रदं परं पुरुषगूढाचारेण अभिसरति इति ध्वन्यो अर्थः यथा जारः लौकिके सन्दर्भे परमपुरुषः महाभोगं प्रयच्छति तत्र ऐहिकम् एव सच्चन्दनवनितादि और यद्वा परपुरुष ये संसर्गादि भोगः लौकिक भोगः एव किन्तु अविचारिणी कुण्डलिनी अत्र परमपुरुषं प्राप्य महाभोगं प्राप्नोति निजानन्दलवीभूत ब्रह्माद्यानंद संततिः तो निर्गुणं कीदृशं पुरुषं किं विशिष्टं पुरुषं निर्लक्षणं निर्गतानि लक्षणानि यस्मात् तं लक्षणानि निरूपितादि और यत्किमपि लक्षणानि सन्ति लक्ष्याः लक्ष्यस्य वस्तुनो लक्ष्यान्तरमेलनं दृष्टा लक्ष्यं भवति लक्ष्यं लक्षणा लक्ष्यं मन्दरेण लक्षणाय अनुभवति लक्षणं गो लक्षणं भवति लक्ष्या गौ लक्षणं गोत्वम् एवं शर्मा एवम् आचार्य गोत्वं शासनादिमत्वं वा लक्षणात् लक्षणं लक्ष्यागौ गोत्वं स्वरूपतः लक्षणं पुनश्च शासनादिमत्वं तत्र स्वरूपं दृष्ट्वा कृतं लक्षणम् अतः गोत्वं लक्ष्यतावच्छेदकम् उच्यते मूललक्षणं तु शासनादिमत्वमेव न हि लक्षणमन्तरेण लक्ष्यत्वा लक्ष्यमन्तरेण लक्षणानुपपत्ते लक्षणाय अनुभवते पुरुषः लक्ष्य एव अत एव तत्र लक्षणादीनाम् अभावः निर्गुणं लक्षणावर्जितम् अलक्ष्यं कुलरूपविवर्जितं कुलं येन कुलेन रूपेण च विवर्जितं महाकवयः वपुर्विरूपाक्षमलक्ष्यजनमदा दिगम्बरत्वेन निवेदितं वसु वरेषु यद्वालमृगाक्षिमृग्यते ततस्ते किं व्यस्तमपि त्रिलोचने ये पंचमे सर्गे वर्तते पंचमे सर्गे मन्ये यत्र सप्तर्षयः भगवतीं व्यामोहयन्ति वपुर्विरूपाक्षमलक्ष्यजनमदा दिगम्बरत्वेन निवेदितं वसु तत्र विरूपाक्षम् अलक्ष्यजनमता विरूपाक्षस्य विरूपाक्षः नाम रूपादिभ्यः अतीतः
तो तस्य शरीरम अलक्ष्य जन्मता शरीरेणैव तस्य अलक्ष्य जन्मता कः पिता कः माता कः पितामहः कः प्रपितामहः कः वद्पितामहः इति निर्णेतुं न शक्यते अलक्ष्य जन्मता बहुशा एव परिचीयते दिगंबरत्वेन निवेदितं वरनारायणस्य पार्श्वे वरस्य पार्श्वे धनं कति वर्तते इदानीं तु विवाहादिप्रसङ्गे सर्वादौ धनं पृच्छते कियद् वेतनं प्राप्यते सञ्चयः कति वर्तते तो तद्दिगम्बरत्वेनैव सम्पूर्णं सूचितं विज्ञापितं वरेषु वरेषु यद् बालमृगाक्षं विद्यते तदस्ति किं व्यस्तमभित्रलोचने तो यत् वरेषु यत्किमपि कन्याभिः यत् मृग्यते अनुसन्धीयते कि मम वरः ईदृशः स्यात् तादृशः स्यात् रूपवान् स्यात् आढ्यः स्यात् तत्र किं भवति सर्वादौ वयः गुणं शीलं कुलम् और वित्तं वयः वित्तं गुणं शीलं कुलम् इति महिलादिभिः अन्विष्यते इति तत्सर्वं वरेषु यद् बालमृगाक्षे मृग्यते तदस्ति किं व्यस्तमपि त्रिलोचने तत्र त्रिलोचने तत्सर्वं व्यस्तम् एव तत्सर्वं तत्र अर्थान्तर्भूये एवं वर्तते ततः स्वच्छन्दरूपा तु परिभ्रम्य जगत् पुनः तेन चारेण सन्तुष्टा पुनरेकाकिनी सती तदनन्तरं शिवेन चिरं यावत् सामरस्यं प्राप्ताः सा पुनः अवरोहवेलायाम् अवरोहसमये एकाकिनी अर्थात् तत्र उन्मनी अवस्थां प्राप्ताः तथा अवरोहे पुनः शिवात्मैक्यं न मुच्यते तत्र अत्र एकाकिनी सती नाम सर्वापि भगवत्याः कलाः यद्वा रश्मयः ऐकलोल्यतां भगवत्याम् एव अमृतद्रवरूपिण्याम् एकाकारतां प्राप्नोति अत एव एकाकिनी सती ततः स्वच्छंद ततः सहस्रारात् स्वच्छंदरूपा तु परिभ्रम्य जगत् पुनः तेन चारेण संतुष्टा पुनरेकाकिनी सती मूलाधारे एकाकिनी भगवती न्यस्ते मूलालबालकुहरादुदिता भवानी निर्विद्य षट्सरसिजानि तलिल्लतीव भूयोऽपि तत्र विशसि ध्रुवमण्डलेन्दु निश्यन्दमान परमामृत तोयरूपा वद्य एतावता विरमिष्यामः अस्य श्वः इतः अग्रे श्वः ध्येष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्म परमार्थावास नारायण Elgi Peppada, Uttarpuraya. प्रणाम स्वामी जी। हाँ भूमि इज हियर टू। प्रणाम स्वामी जी। हाँ नारायण नारायण प्रणाम स्वामी। आप कैसे हैं स्वामी जी? अच्छा स्वामी जी ने ऐसे किया तुझे।